अथ पञ्चपञ्चाशः सर्गः। वज्रदंष्ट्रम् हतम् श्रुत्वा वालिपुत्रेण रावणः बलाध्यक्षमुवाचेदम् कृताञ्जलिमुपस्थितम्। शीघ्रम् निर्यान्तु दुर्धर्षा राक्षसा भीमविक्रमाः अकम्पनम् पुरस्कृत्य सर्वशस्त्रास्त्रकोविदम्। एष शास्ता च गोप्ता च नेता च युधिसत्तमः भूतिकामश्च मे नित्यम् नित्यम् च समरप्रियः। एष जेष्यति काकुत्स्थौ सुग्रीवम् च महाबलम् वानरांश्चापरान् घोरान् हनिष्यति न संशयः। परिगृह्य सतामाज्ञाम् रावणस्य महाबलः बलम् सम्प्रेरयामास तदा लघुपराक्रमः। ततो नानाप्रहरणा भीमाक्षा भीमदर्शनाः निष्पेतो राक्षसा मुख्या बलाध्यक्षप्रचोदिताः। रथमास्थाय विपुलम् तप्तकाञ्चनभूषणम् मेघाभो मेघवर्णश्च मेघस्वनमहास्वनः राक्षसैः संवृतो घोरैस्तदा निर्यात्यकम्पनः। न हि कम्पयितुम् शक्यः सुरैरपि महामृधे अकम्पनस्ततस्तेषामादित्य इव तेजसा। तस्य निर्धावमानस्य संरब्धस्य युयुत्सया अकस्माद्दैन्यमागच्छद्धयानाम् रथवाहिनाम् व्यस्फुरन्नयनम् चास्य सव्यम् युद्धाभिनन्दिनः। विवर्णो मुखवर्णश्च गद्गदश्चाभवत्स्वनः अभवत्सुदिने काले दुर्दिनम् रूक्षमारुतम्। ऊचुः खगमृगाः सर्वे वाचः क्रूरा भयावहाः ससिंहोपचितः स्कन्धः शार्दूलसमविक्रमः तानुत्पातानचिन्त्यैव निर्जगामरणाजिरम्। तथा निर्गच्छतस्तस्य रक्षसः सह राक्षसैः बभूव सुमहान्नादः क्षोभयन्निव सागरम्। तेन शब्देन वित्रस्ता वानराणाम् महाचमूः द्रुमशैलप्रहाराणाम् योद्धुम् समुपतिष्ठता। तेषाम् युद्धम् महारौद्रम् सञ्जज्ञे कपिरक्षसा। राम रावणयोरर्थे समभित्यक्तदेहिनः सर्वे ह्यतिबलाः शूराः सर्वे पर्वतसन्निभाः। हरयो राक्षसाश्चैव परस्परजिघांसया तेषाम् विनर्दताम् शब्दः संयुगेत तरस्विनाम्। शुश्रुवेषु महान् कोपादन्योन्यमभिगर्जताम्। रजश्चारुणवर्णाभम् सुभीममभवद्भृशम् उद्धृतम् हरिरक्षोभिः संरुरोध दिशो दश। अन्योन्यम् रजसा तेन कौशेयोद्धत पाण्डुना संवृतानि च भूतानि ददृशुर्नरणाजिरे। न ध्वजो न पताका वा चर्म वा तुरगोऽपि वा आयुधम् स्यन्दनो वापि ददृशे तेन रेणुना। शब्दश्च सुमहांस्तेषाम् नर्दतामभिधावताम् श्रूयते तुमुलो युद्धे न रूपाणि चकाशिरे। हरीनेव सुसंवृष्टा हरयो जघ्नुराहवे राक्षसा राक्षसांश्चापि निजघ्नुस्तिमिरे तदा। ते परांश्च विनिघ्नन्तः स्वांश्च वानरराक्षसाः रुधिरार्द्राम् तदा चक्रुर्महीम् पङ्कानुलेपनाम्। ततस्तु रुधिरौघेन सिक्तम् ह्यपगतम् रजः शरीरशवसङ्कीर्णा बभूव च वसुन्धरा। द्रुमशक्तिगदा प्रासैः शिलापरिघतोमरैः राक्षसा हरयस्तूर्णम् जघ्नुरन्योन्यमोजसा। बाहुभिः परिघाकारैर्युध्यन्तः पर्वतोपमान् हरयो भीमकर्माणो राक्षसान् जघ्नुराहवे। राक्षसास्त्वभिसङ्क्रुद्धाः प्रासतोमरपाणयः कपीन्निजघ्निरे तत्र शस्त्रैः परमदारुणैः। अकम्पनः सुसङ्क्रुद्धो राक्षसानाम् चमूपतिः संहर्षयति तान् सर्वान् राक्षसान् भीमविक्रमान्। हरयस्त्वपि रक्षांसि महाद्रुममहाश्मभिः विदारयन्त्यभिक्रम्य शस्त्राण्याच्छिद्य वीर्यतः। एतस्मिन्नन्तरे वीरा हरयः कुमुदो नलः मैन्दश्च द्विविधः क्रुद्धाश्चक्रुर्वेगमनुत्तमम्।
ते तु वृक्षैर्महावीरा राक्षसानाम् च मुमुखे कदनम् सुमहच्चक्रुर्लीलया हरिपुङ्गवाः ममन्थू राक्षसान् सर्वे नानाप्रहरणैर्भृशम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 55 सर्गः।